इदानीं पञ्चदशपाठस्य अभ्यासं कुर्मः। कृपया ये अद्य सम्भाषणं न कृतवन्तः ते हस्तम् उन्नयन्तु। ज्योतिलक्ष्मी भगिनी। नमस्ते भगिनी। नमस्ते। विरामदिनेषु दिनेशः कुत्र अगच्छत्? विरामदिनेषु दिनेशः कोल्कत्तानगर्यां तस्य अग्रजायाः गृहम् अगच्छत्। दुर्गापूजा कुत्र प्रसिद्धा? दुर्गापूजा कोल्कत्ता नगरे प्रसिद्धा। दुर्गापूजां द्रष्टुं का आग्रहम् अकरोत्? दुर्गापूजां द्रष्टुं दिनेशस्य अग्रजा आग्रहम् अकरोत्। नवरात्रोत्सवः कति दिनानि प्रचलति? नवरात्रोत्सवः 10 दिनानि यावत् प्रचलति। सम्यक् भगिनि, धन्यवादः। धन्यवादः। उत्तराणि पश्यामः। अत्र अन्ते नवरात्रोत्सवः 10 दिनानि यावत् इत्यपि वक्तुं शक्यते। कोल्कत्ता नगरे अथवा कोल्कत्ता नगर्याम् उभयमपि साधु। अग्रे प्रवीण महोदय। आदिशक्तेः कति रूपाणि सन्ति? आदिशक्तेः 3 रूपाणि सन्ति। महेशः गतवर्षे कुत्र अगच्छत्? महेशः गतवर्षे कर्णाटके अगच्छत्। जैत्रयात्रा कर्णाटके कुत्र प्रसिद्धा? जैत्रयात्रा कर्णाटके मैसूरनगरे अपि प्रसिद्धा। सम्यक्, धन्यवादः महोदय। उत्तराणि पश्यामः। अत्र 3 रूपाणि इत्यपि वक्तुं शक्यते, अथवा महाकाली महालक्ष्मीः महासरस्वती इति 3 रूपाणि सन्ति इत्यपि वक्तुं शक्यते। अत्र गतवर्षे कुत्र अगच्छत् इति अस्ति। मैसूरु नगरे अगच्छत् इति असाधु प्रयोगः। नगरम् अगच्छत्। कुत्र अस्ति इति प्रश्नः चेत् मैसूरु नगरे अस्ति। सप्तमी विभक्तिः इन् इति यद् आङ्ग्लभाषया वदामः तत्र सप्तमी विभक्तिः भवति। अतः मैसूरु नगरम् अगच्छत्। अत्र अधः एव पश्यन्तु, कर्णाटके कुत्र प्रसिद्धा। अत्र कर्णाटके इत्यनेन सप्तमी विभक्तिः निर्दिष्टा। कुत्र इत्यपि तत्र सप्तमी विभक्तिः एव अपेक्षिता। कर्णाटके मैसूरु नगरे, इन् मैसूर् यथा वदामः तथा मैसूरु नगरे इति सप्तमी भवति। परन्तु पूर्वस्मिन् उत्तरे मैसूरु नगरे अगच्छत् इति न भवति, परं मैसूरु नगरम् अगच्छत्
इत्येव भवति। अग्रे कृष्णमूर्ति महोदय। जैत्र यात्रा कर्नाटके कुत्र भगवती देवी कैः अंशैः आविर्भूता? भगवती देवी त्रिमूर्तीनाम् इतरेषां च देवतानाम् अंशैः आविर्भूता। दुर्गा देवी केन सह युद्धम् अकरोत्? दुर्गा देवी महिषासुरेण सह युद्धम् अकरोत्। कस्मिन् दुर्गा देवी अग्रे दर्शयामि। धन्यवादः। धन्यवादः। उत्तराणि अवलोकयामः। अग्रे राजमातंगी भगिनी। नमस्ते महोदय। नमस्ते। कस्मिन् दिने दुर्गा देवी महिषासुरम् अमारयत्? दशमे दिने देवी महिषासुरम् अमारयत्। कदा विद्यारम्भाय प्रशस्तं दिनमिति मन्यन्ते? विद्यारम्भाय विजयदशमी प्रशस्तं दिनमिति मन्यन्ते। उत्तराणि पश्यामः। धन्यवादः भगिनी। धन्यवादः। अत्र एवं 9 दिनपर्यन्तं युद्धं कृत्वा दशमे दिने दुर्गादेवी महिषासुरम् अमारयत् एवमपि वक्तुं शक्यते। दशमे दिने इति साक्षात् अपि वक्तुं शक्यते। अग्रे सीतारामन महोदय। रेखांकितपदानि अवलम्ब्य प्रश्नवाक्यनिर्माणं कुरुता। अहं मम अग्रजायाः गृहम् अगच्छम्। त्वं तव कस्याः गृहम् अगच्छतः? अहं मातृपितृभ्यां सह अगच्छम्। त्वं काभ्यां सह अगच्छतः? अगच्छः। कोलकाता नगरे वैभवेन नवरात्रम् आचरन्ति। कुत्र वैभवेन नवरात्रम् आचरन्ति? सम्यक् महोदय। धन्यवादः महोदय। क्षणमेकम् अहम् अत्र परिवर्त्य स्थापयामि। अगच्छः इति सम्यक् एव महोदय। अगच्छः।
दृश्यते खलु? सीतारामन् महोदय दृश्यते खलु? दृश्यते। आम् अस्तु, धन्यवादः महोदय। धन्यवादः। उत्तराणि पश्यामः। अन्येपि हस्तम् उत्तोलयन्तु। अग्रे तत्र माता पितृभ्यां सह इति द्विवचने अस्ति इति कारणतः काभ्यां सह इत्येव दत्तमस्ति। वेङ्कटमहोदय। नमो नमः। नमो नमः। दशमदिने जैत्रयात्रा प्रसिद्धा। दशमदिने किं प्रसिद्धा? आदिशक्तेः त्रीणि रूपाणि सन्ति। आदिशक्तेः कति रूपाणि सन्ति? गतवर्षे सः मैसूरुनगरम् अगच्छत्। कदा सः मैसूरुनगरम् अगच्छत्? सम्यक् महोदय, धन्यवादः। धन्यवादः। अत्र जैत्रयात्रा इति स्त्रीलिङ्गशब्दः। वयम् उत्तरं जानीमः, अतः का प्रसिद्धा इत्येव इति प्रश्नकरणं समीचीनम् इति भासते। यदि उत्तरं न जानीमः तर्हि कदाचित् किं प्रसिद्धम् इति कर्तुं शक्यते, परन्तु यदा वाक्यं दत्वा प्रश्ननिर्माणं कुरुत इति प्रश्नः भवति, तदानीं यद् रेखाङ्कितम् अंडरलाइन यदस्ति तदाधारेण प्रश्नः करणीयः, पुल्लिङ्गः वा स्त्रीलिङ्गः वा इति विज्ञाय। अस्तु, अग्रे अद्याहं प्रथमं भवतां मुखात् वाक्यं श्रोतुम् इच्छामि, अनन्तरं मया अत्र प्रदर्श्यते। अतः केपि सन्ति चेत् हस्तम् उन्नयन्तु। चन्द्ररेखा भगिनी। भगिनी मैडम, वाक्यं रचयत। क्रीडितुं शिशवः सायंकाले उद्याने क्रीडितुं गच्छन्ति। ओके। आम्, उद्याने गच्छन्ति वा उद्यानवनं गच्छन्ति वा? उद्याने क्रीडितुं गच्छन्ति। उद्यानम् ओके। अगच्छम् अहं ह्यः कानि पण्यानि क्रेतुं विपणौ अगच्छम्। विपणीम् अगच्छम्। विपणीम् अगच्छम्। ओके। इदानीम् अहम् अध्ययनार्थं विद्यालयं गच्छामि। द्रष्टुम् अहं कार्यक्रमं द्रष्टुम् अवश्यम् आगमिष्यामि। सम्यक्। इदानीम् उत्तराणि प्रदर्शयामि। ओके। क्रीडापटवः क्रीडितुं क्रीडाङ्गणं गच्छन्ति। अहं नृत्याभ्यासार्थं नृत्यशालाम् अगच्छम्। सः इदानीं वाक्यं पठति। अहं रामनवमी दिने रामं द्रष्टुम् अयोध्यां गमिष्यामि। ओके, थैंक यू। धन्यवादः भगिनी। धन्यवादः। अत्र भवतामपि वाक्यानि लेखितुं शक्नुवन्ति।
एषः विभागः भवन्तः कथं पठितवन्तः इत्येव परीक्षणं भवति अत्र भवताम्। अग्रे वैष्णवी भगिनी। नमो नमः महोदय। नमो नमः। यदि भवत्या वाक्यानि लिखितानि तर्हि पठतु। आम् महोदय। आम्। अद्य लोकयानं न प्राप्तवती, अतः कार्यालयं गन्तुं विलम्बः जातः। सम्यक्। मया सह मम पितुः भगवद्दर्शनार्थं देवालयं गन्तुम् इच्छति। वैभवेन। पुनः मया सह मम पितुः भगवद्दर्शनार्थं देवालयं गन्तुम् इच्छति। अत्र देवस्य दर्शनं वा अथवा पितुः एव दर्शनं वा? देवस्य दर्शनं। तर्हि मया सह मम पिता ओ देवस्य दर्शनार्थं देवालयं किं गच्छति किम्? अस्तु महोदय। वैभवेन भगवत् रामानुजस्य समत्वं प्रतिमा बहु वैभवेन उद्घाटनम् अभवत्। महोदय सहस्रशः means 1000 no? अनेके जनाः इति अर्थे। I don't know महोदय how to अस्तु भगिनि, परन्तु वाक्यानि सम्यक् एव प्रयत्नं कृता, वाक्यरचना सम्यक् एव आसीत्। धन्यवादः महोदय। महोदय फस्ट् क्रीडितुम् अहम् एकं वाक्यं रचयिता, भवती एकवारं शृणोतु। नीरज चोपड़ा युवान् ओलिम्पिक् स्पर्धान् क्रीडितुं प्रोत्साहम् अकरोत्। धन्यवादः महोदय। इदानीम् अत्र विद्यमानान् पठतु भगिनि। दृश्यते वा स्क्रीन्? आं महोदय। आम्। पाठे संशयः अस्ति, अतः दिनेशः प्रश्नं पृच्छति। प्रधानमन्त्री सचिवैः सह चर्चित्वा भारतीयान् रक्षति। महाराष्ट्रे गणेशोत्सवं वैभवेन आचरन्ति। सहस्रशः जनाः भिन्न भिन्न प्रदेशेभ्यः कुम्भमेलं द्रष्टुम् आगमिष्यन्ति। सम्यक् भगिनि, धन्यवादः। धन्यवादः भगिनि। अग्रे कः एषः 2BM57? कृपया भवतां नाम एव तत्र रीनेम कुर्वन्तु। राम राम महोदय। राम राम राम। महोदयस्य नाम? घनश्याम नानमोटे। आमाम्, अस्तु। स्क्रीन् दृश्यते खलु महोदय? पूजयन्ति, पूजा धातु लट् लकारा प्रथम पुरुष बहुवचन तृतीय पुरुष। तृतीय पुरुषः वा उत्तम पुरुषः? पूजयन्ति
प्रथम पुरुष बहुवचन। आम् अगच्छत् गम धातु लंग लकार प्रथम पुरुष एक वचन। शक्यते शक्ल धातु लट लकार आत्मनेपदी प्रथम पुरुष एक वचन। अपश्यन् दृश्य धातु लंग लकार प्रथम पुरुष बहुवचन। आसीत् अस् धातु लंग लकार प्रथम पुरुष एक वचन। अगच्छम गम धातु लंग लकार उत्तम पुरुष एक वचन। मिलामः मिल धातु लट लकार उत्तम पुरुष बहुवचन। कुर्वन्ति क्रू दृक्कुन् लट लकार प्रथम पुरुष बहुवचन। सम्यक् उक्तं, परन्तु तत्र बहुवचनम् इति कथनं समीचीनम् इति भासते। ओके अस्तु, अस्तु, धन्यवादः महोदय। धन्यवादः। अस्तु, अग्रे। मनस्वी चंद्रशेखर भगिनी। वदतु भगिनी, स्क्रीन् न दृश्यते। अधुनापि न दृश्यते वा? इदानीं दृश्यते। आम्। जैत्रयात्रा ऋकारान्तः स्त्रीलिङ्गः विभक्ति प्रथमा विभक्ति एकवचनं। त्रिमूर्तीनां त्रिमूर्ति इकारान्तः लिङ्गः पुल्लिङ्गः स्त्रीलिङ्गः वा षष्ठी विभक्ति बहुवचनं। देव्याः देवी ईकारान्तः स्त्रीलिङ्गः प्रथमा विभक्ति बहुवचनं। देव्याः देव्याः षष्ठी विभक्ति एकवचनं। पंचमी षष्ठी दोनों अपि ओके। महासरस्वत्याः महासरस्वती ईकारान्तः स्त्रीलिङ्गः पंचमी षष्ठी एकवचनं। देन भारते भारत अकारान्तः पुल्लिङ्गः सप्तमी विभक्ति एकवचनं। देन नपुंसकलिङ्ग वा? ओके। अग्रजायाः अग्रजा आकारान्तः स्त्रीलिङ्गः षष्ठी विभक्ति पंचमी षष्ठी एकवचनं। देन नगरे नगरं that is अकारान्तः नपुंसकलिङ्गः सप्तमी विभक्ति एकवचनं। देन दिने दिनं अकारान्तः नपुंसकलिङ्गः सप्तमी विभक्ति एकवचनं। सम्यक् भगिनि, धन्यवादः। अत्र नगरे दिने इति नगरं नगरे नगराणि इति द्विवचनरूपमपि अस्ति, परन्तु पाठे मैसूरु नगरे दिने दशमे दिने इति सप्तमी विभक्तिः एव प्रयुक्तम् इति कारणतः अत्र सप्तमी विभक्तिः एव दत्ता।
भारतम् इति नपुंसकलिङ्गः एव। यदि भारतदेशः इति उच्यते तर्हि देशः इति पुल्लिङ्गशब्दः। तदानीं भारतदेशे इति अस्ति चेत् तदानीम् अकारान्तः पुल्लिङ्गः सप्तमी एकवचनम् इति भवति। अग्रे अरुण महोदय। नमस्ते भगिनी। नमस्ते। भवान्, भवती, भवती, सा, सः, अग्रजा, अग्रजः, माता, पिता, देवी, देवः, कस्य, कस्या, भगवती, भगवतः, अस्मिन्, अस्मिन् न जानामि। अस्याम्। अस्यां। धन्यवादः महोदय। धन्यवादः। भगवती, भगवान् इति भवति। अन्यत् सर्वं सम्यक् एव उक्तम्। अग्रे अनूप कुमार महोदय। अनूप कुमार महोदय अस्ति वा? प्रायः नास्ति इति मन्ये। निकुंज महोदय। निकुंज महोदय आं अस्ति भगिनि। वा? आम्। आम् आम्। पर्यायपद पुनः अहं न जानामि। अस्तु। प्रदर्शयामि, पठति वा महोदय? आम् आम् निश्चयेन। आम्। पुनः मुहुः असकृत उत्सवः क्षणः उद्वः उद्धवः उद्धर्षः महः पिता तातः जनकः माता जननी अम्बा प्रसूः पूजा अर्हणा अपचिति नमस्या सपर्च्या देवः सुरः अमरः निर्जरः सिंहः मृगेन्द्रः हर्यक्षः केसरी हरिः पंचनखः ख्यातः प्रसिद्धः प्रतीतः विज्ञातः प्रथितः प्रथितः विश्रुतः। सम्यक् महोदय, धन्यवादः। धन्यवादः। अत्र सपर्या इति एकः एव यकारः। सिंहस्य हरिः इत्यपि पर्यायपदम् अस्ति। अतः यत्र कुत्रापि वाक्ये वा भवतु अथवा पद्ये गद्ये वा भवतु
हरिः इत्यनेन तत्र सन्दर्भानुसारं कः इति स्वीकरणीयः भवति। अग्रे अशोक महोदय। राम राम भगिनी। राम राम राम। पाठयामि, अनुवदतु। अमरः सिंहो मृगेन्द्रः पञ्चास्यः। सिंहो मृगेन्द्रः पञ्चास्यः। पुनः सिंहो मृगेन्द्रः पञ्चास्यः। हर्यक्षः केसरी हरिः। हर्यक्षः केसरी हरिः। हर्यक्ष केसरी हरिः। अग्रिममपि पाठयामि। क्षण उद्धर्षो। शन उद्धर्षो। शन उद्धर्षो। मह उद्धव उत्सवः। मह उद्वह उत्सवः। मह उद्धव उत्सवः। मह उद्धव उत्सवः। धन्यवादः महोदय। अत्र पदच्छेदः अपि मया दर्शितः। सिंहः मृगेन्द्रः पञ्चास्यः हर्यक्षः केसरी हरिः इति सिंहशब्दस्य पर्यायपदानि। एवमेव उत्सवः इत्यस्य क्षणः, उद्धर्षः, महः, उद्धवः, उत्सवः इति पर्यायपदानि। अग्रे गायत्री भगिनी। राम राम भगिनी। राम राम राम। पाठयामि, अनुवदतु। पूजा नमस्यापचितिः। पूजा नमस्यापचितिः। पुनः पूजा नमस्यापचितिः। सपर्यार्चार्हणाः समाः। सपर्यार्चार्हणाः समाः। सपर्यार्चार्हणाः समाः। माता इत्यस्य जनयित्री प्रसूर्माता। जनयित्री प्रसूर्माता। जनयित्री प्रसूर्माता। जननी। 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 अस्तु, धन्यवादः भगिनी। धन्यवादः भगिनी। अत्र पूजा शब्दस्य पर्यायपदानि एवं सन्ति। पूजा, नमस्या, अपचितिः, सपर्या, अर्चा, अर्हण इति। समाः इत्यस्य अर्थः एतानि सर्वाणि पदानि अपि समानविभक्त्यन्तानि इति। समाः आकारान्तः स्त्रीलिङ्गशब्दाः इत्येव उक्ताः अत्र। अनन्तरं माता इत्यस्य जनयित्री, प्रसूः, माता, जननी इति पर्यायपदानि।